स्वागतम्। नैव शीघ्रं कंप्यूटर् मध्ये शीघ्रं नैव आगच्छति। श्लोकं वदतु। जन्माद्यस्य यतोऽन्वयात् तरतश्चार्थ्येष्वभिज्ञः स्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यत्सूरयाः तेजो वारिमृतं यथा विनिमयो यत्र सर्गो मृषा नम्नः स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोञ्झितकैतवोऽत्र परमो निर्मत्सराणां सतम् वेद्यं वास्तवमात्रवास्तु शिवदं तपत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते तकृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। हरे नमः। कः श्लोकः? तिनात्मनात्मानमुपैति शान्तं विज्ञानतत्त्वं वा? मनोमयं देवमयं विकार्यं संसाद्यमत्या सह तेन याति। विज्ञानतत्त्वं गुणसन्निरोधं तेन आत्मना आत्मानम् उपैति शान्तिम् आनन्दमयः अवसाने सर्वात्मके ब्रह्मणि वासुदेवे इति एतदपि उक्तम्। एतां गतिं भगवतः एतां गतिं भागवतो गतो यः तवै पुनर्नेह विषज्यतेऽङ्ग एते श्रुतीते नृपवेदगीते त्वयाभिपृष्टेऽथ सनातने च ये द्वे पुरा ब्रह्मण आह पृष्टः आराधितो भगवान् वासुदेवः गुणसन्निरोधं निर्गुणं वासुदेवम् एतां गतिं गतो न विषज्यते वासुदेवाश्रिता देवा ब्रह्माद्या मुक्तबन्धनाः आवृतिं नैव यान्ति ते भुञ्जते तु पृथक् भोगान् आनन्दं तत्स्वरूपकं स्वरूपं च पृथक् तेषाम् आविष्टग्रहवत् भवे काण्डे एतदपि उक्तम् एतावत्पर्यन्तम् अभूत्। न ह्यतोऽन्यः शिवः पन्ताः विश्रुतः संस्कृताविह वासुदेवे भगवति भक्तियोगो यतो भवेत्। अतः एतां श्रुतिं भगवतः गतः यः एतां गतिं भागवतो गतो यः भागवतः भागवतो नाम आचार्य न श्रुतम् अस्माभिः सम्पर्कदोषः भवतः अस्ति। किमपि न श्रूयते। Это у Ачари, да? आचार्य हरि ओम्। न श्रूयते किमपि।
नापि ब्रह्मणा परस्परञ्च ऐक्यं समुद्रे ब्रह्मापि साक्षात् चतुर्मुख ब्रह्मापि भगवतः सायुज्यम् उपलभ्यते। हरि ओम्। हरि ओम्। अतः यदा ब्रह्मापि भगवता साकं सायुज्यं गच्छति, भगवच्छरीरमेव अनुप्रविशति सः, तथापि तत्र आनन्दसङ्करः न भवति। अर्थात् ब्रह्मणा यः आनन्दः बुध्यते, ब्रह्म साक्षात् विष्णुः यम् आनन्दम् अनुभवति, तदेव आनन्दं ब्रह्म न अनुभवति। यद्यपि सायुज्यमोक्षः भवति, साक्षात् भगवतः अन्तः प्रविशति, भगवत्करेण सः खादति, भगवदिन्द्रियैः एव कार्यं करोति, एतत् सर्वं समीचीनं, परन्तु आनन्दस्य साङ्कर्यं तत्र न विद्यते। अर्थात् भगवतः विष्णोः यः आनन्दः वर्तते, स एव आनन्दः अनेन न अनुभवति, सः तमेव आनन्दम् अयं न अनुभवति। अतः आनन्दसङ्करः नास्ति, तत्रापि स्वामिदासभावः भवत्येव। मुक्त्यनन्तरं सायुज्यप्राप्त्यनन्तरमपि साक्षात् भगवान् विष्णुः कृष्णः स्वामी एव वर्तते। अयं ब्रह्मा दासः, तत्रापि स्वामिदासभावः वर्तते एव, न आनन्दसङ्करः। नापि ब्रह्मणा परस्परम् ऐक्यञ्च, परस्परम् ऐक्यं भवति वा? यतः भगवतः शरीरं प्रविशति, एवञ्च भगवतः शरीरं यदि प्रविशति ब्रह्मा, तदानीं किम् ऐक्यं भवति वा? नैव ऐक्यं भवति, ऐक्यं नास्ति। सायुज्य मुक्तिः भवति, तथापि ऐक्यं न। यथा ऐक्यवत् अस्माकं दृश्यते, पृथक् रूपेण न दृश्यते। ओ ऐक्यं गतः इति उच्यते, न ऐक्यं गच्छति। यतः इदानीं समुद्रे प्रविष्ट नदीवत्, इदानीं नदी किं करोति? समुद्रं प्रविशति। अनन्तरम् अस्माभिः अत्र नदी वर्तते इति नद्याः तथा समुद्रस्य भेदं वयं द्रष्टुं न शक्नुमः, परन्तु योगिनः तत् पश्यन्ति। योगिनः तद् द्रष्टुं ते शक्नुवन्ति। अत्र गङ्गानदी वर्तते, यद्यपि समुद्रं प्रविष्टा गङ्गानदी, यमुनानदी समुद्रं प्रविशति वा? तदानीं अत्र गङ्गानदी वर्तते, अत्र पल्गुनी वर्तते इति समुद्रमध्येपि नदीनां साक्षात् दर्शनं योगिनः कुर्वन्ति, अस्माकं न भवति। तत्रापि नदी किं समुद्रेण साकं नदी किम् ऐक्यं गच्छति वा? नैव ऐक्यं गच्छति। तत्र पुनः सः इव तत्र तिष्ठति, तावदेव, न पुनः ऐक्यं। तद्वदेव यदा ब्रह्मा मुक्त्यनन्तरं विष्णोः शरीरं प्रविशति, तेन हस्तेनैव अयं भोगम् अनुभवति, तथापि ऐक्यं नास्ति इति उच्यते। तदेव वैशब्देन तदेव उक्तम्। एतां गतिं भागवतो गतो यः स वै पुनर्नेह विषज्यतेऽङ्ग। स वै ननु इतः आनन्दाश्रये न इह विषज्यते इति इदं युक्तम्। तदभावे प्रशंसामात्रमिदं किं न स्यात् इत्येतत् चोद्यं। तदेव उच्यते
इतः आनन्दातिशये नेह विषज्यते पुनः सः संसारं प्रति नैव आगच्छति कुतः न आगच्छति संसारे यः आनन्दः भवति ततोप्यधिकरूपेण तत्र आनन्दः भवति इति दृष्ट्या अत्र नैव आगच्छति नेह विषज्यते इति इदं युक्तं तदभावे प्रशंसामात्रमिदं किं न स्यात् केवलं प्रशंसा अत्र क्रियते इति किं न स्यात् इत्येतत् चोद्यं वासुदेवाश्रिता देवाः ब्रह्माद्याः मुक्तौ मुक्तबन्धनाः इत्यादिना परिहर्तव्यम् वासुदेवाश्रिताः देवाः ब्रह्माद्याः मुक्तबन्धनाः तत्र तेषां बन्धनादिकं संसारबन्धनादिकं तेषां नास्ति इत्येव उच्यते वासुदेवाश्रिता देवा ब्रह्माद्या मुक्तबन्धनाः वेददृष्ट्याभिमानेन च अवृत्तिं चैव यान्ति ते भुञ्जते तु पृथक् भोगान् आनन्दं तत्स्वरूपकं स्वरूपं च पृथक् तेषाम् आविष्टग्रहवत् भवेत् इति एतदेव अस्माभिः वारं वारम् अस्माभिः उक्तम् अर्थात् तत्र किमुच्यते भागवतः गतः प्राप्तः स पुनः संसारे न विषिध्यते न पुनः आवर्तते अत्र पृथिव्याद्यव्यक्ततत्त्वान्तं तत्त्वानां स्वस्वकारणेषु लयः भवति तदभिमानिनां देवानां पुनः स्वोत्तमप्रवेशद्वारा महत्तत्त्वगतब्रह्माणं प्रविष्टानां तज्जनके वासुदेवे प्रवेशः इतरेषां ज्ञानिनां तु उक्ततत्त्वाभिमानिनः द्वारमात्राणि इति ज्ञातव्यम् एवमुक्तं मार्गद्वयं वेदप्रतिपाद्यत्वात् हरिं सम्प्रदायगतत्वाच्च नाश्रये न अश्रद्धेयम् एवञ्च इति सूचयन् कस्मादुक्तम् अपृष्टम् इत्याशङ्काञ्च परिहरन् अत्र उपसंहरति एते श्रुति इति एतदुक्तम् एते श्रुति ते नृपवेदगीते तदेव उक्तं पुनरावृत्तिमार्गौ वेदगीते द्वे श्रुति अशृण्वम् द्वे श्रुति अशृण्वम् इति वेदे उक्तम् द्वे श्रुति वेदगीते द्वे श्रुति अशृण्वम् इत्यादि वेदप्रतिपाद्ये त्वया अभिपृष्टः इति यच्छोतव्यं ब्रूहि अथवा यद्वा विपर्ययम् इति प्रश्नाभ्याम् अर्थात् उक्तमार्गयोः अपि पृष्टत्वात् इति आशयः सनातने प्रतिकल्पभाविन्यौ यः भगवान् वासुदेवः साक्षात् स्वयमेव ब्रह्मणे आह ये च सनातने अत एव वेदगीते त्वया विपृष्टे च ते श्रुति एते पूर्वोक्त इत्यर्थः रात्रीः ईडाभिः रान्नी ईडाभिः इडा इति उच्यते इडाभिः पितॄणाम् इत्यादिना अपुनरावृत्ति मार्गस्य अपि उक्तत्वात् तदेव मार्गद्वयं कथमुक्तम् इति चेत् वेदे एव मार्गद्वयम् उक्तं वर्तते इत्येतत् सर्वम् अत्र प्रतिपादितम् एते श्रुति ते नृपवेदगीते त्वया विपृष्टे यत सनातने च ये द्वे पुरा ब्रह्मण आहवृष्टः आराधितो भगवान् वासुदेवः ब्रह्मणा आराधितः भगवान् एव मार्गद्वयविषयेऽपि सम्यक् उक्तवान् इत्येतत् सर्वम् अत्र उच्यते
अनन्तरं अतः किम् इत्येतत् सर्वम् उच्यते पुनः। अनन्तरं एतदुक्त्वा न ह्यतोऽन्यः शिवः पन्ताः विश्रुतः संसृताविव वासुदेवे भगवति भक्तियोगो यतो भवेत्। अतः इति उच्यते अतः अत्र निःश्रेयस यस्य मोक्षापेक्षा वर्तते, मम मुक्तिः स्यात् इति यस्य अपेक्षा वर्तते, तेन किं करणीयम् इति उच्यते। श्रीभागवतमेव अभ्यसनीयम्। अतः यस्य पुरुषस्य मुक्त्यपेक्षा वर्तते सः पुरुषः भागवतग्रन्थं सः पुरुषः भागवतं सः पठेत्, तस्य अध्ययनं करणीयम्, अध्येतव्यम्। तदुच्यते न हि अतो अन्यः शिवः पन्थाः यः संसृतौ अतः भागवताख्यात् ग्रन्थात् विश्रुतः शिवः पन्थाः नास्ति। प्रसिद्धः अन्यः यः कोऽपि ग्रन्थः न वर्तते। सज्जनकरुणया भगवतोक्तत्वात्, यतः सज्जनेषु भगवतः महती दया आसीत्, अत एव नारदपृष्टः भगवान् वेदव्यासः श्रीमद्भागवतम् आह। कुतः? सज्जन उद्धरण इच्छया। अतः न ह्यतोऽन्यः शिवः पन्थाः विश्रुतः संसृताव्यः वासुदेवे भगवति भक्तियोगो यतो भवेत्। यतः एकस्य प्रतिभातन्तु कृतकान् न विशिष्यते इति वर्तते। अतः आप्तिमूलत्वेन तदुक्तं प्रमाणमेव। तदेव उच्यते। एतत् केन उक्तं? भगवता व्यासेन उक्तम्। एवञ्च अत्र किं प्रमाणम् इति चेत् आप्तोक्तत्वात् इदं प्रमाणं भवति। आप्तिमूलत्वेन तदुक्तं प्रमाणमेव। तदेव उच्यते। भगवान् ब्रह्म वासुदेवे भगवति भक्तियोगो यतो भवेत्। यतः भागवतस्य अध्ययनेन अस्माकं भक्तियोगः भगवति भवति। अन्येषां ग्रन्थानाम् अध्ययनेन एतादृशभक्तियोगः न उपलभ्यते। अतः भागवतस्य अध्ययनेन यश्च भक्तियोगः अस्माकम् उपलभ्यते सः भक्तियोगः अन्यस्मात् नैव उपलभ्यते। अतः भक्तियोगस्य प्राप्तिकारणात् भागवतमेव अस्माभिः सम्यक् पठनीयम् इति उच्यते। भगवान् ब्रह्मकार्स्नेन त्रिः अन्वीक्ष्य मनीषया तद्दिहि अपश्यत् कूटस्थे रतिः आत्मन्यतो भवेत्। एतद् न ह्यतोऽन्यः शिवः पन्था विश्रुतः संसृताव्यः वासुदेवे भगवति भक्तियोगो यतो भवेत्। अतः भगवान् वेदव्यासः करुणया ग्रन्थमिमम् उवाच। अतः भागवतात् मोक्षसाधनीभूतः ग्रन्थः अन्यः अस्माकं कलियुगे नैव उपलभ्यते। संसारे अल्प आयुष्यवतां मनुष्याणाम् अन्यः मार्गः नास्ति। कृतयुगे द्वापरे त्रेतायुगे च आसीत्, परन्तु अस्मिन् कलियुगे भागवताद् अन्यग्रन्थः एतादृशः न अस्माकं नैव उपलभ्यते इति उच्यते। अतः भागवतेनैव भगवति वासुदेवे अस्माकं भक्तियोगः उपलभ्यते, भक्तियोगः साध्यः। अतः यद् भगवान् आह अथो भागवताख्यात् ग्रन्थात् शिवपन्थाः न। वेदव्यासः कः? स तु साक्षात् भगवान् एव। अतः साक्षात् भगवान् एव भागवतम् उक्तवान्। अतः
तस्मात् ग्रन्थात् अन्यग्रन्थः अस्माकं मोक्षकारणीभूतः न उपलभ्यते कलियुगे तत्रापि संसारे विद्यमानानाम् अल्पायुषाम् अस्माकं भागवतादन्यग्रन्थो नास्ति इति उक्तम्। भागवतस्य महत्त्वम् एतदेव। किं भगवान् ब्रह्मकार्तेन त्रिः अन्वीक्ष्य मनीषया तदुच्यते। भगवान् ब्रह्म कार्स्तेन त्रिः अन्वीक्ष्य मनीष्या तद्दिह्य पश्यत्कूटस्थे रतिः रतिः आत्मन्यतो भवेत्। परमात्मनः दर्शनेन यत् सुखम् अस्माकम् उपलभ्यते तदुच्यते अत्र। परमात्मनः दर्शनेन यत् सुखम् अस्माकम् उपलभ्यते तत् सुखस्य कश्चन भागः किञ्चित् सुखम् अस्माकं भागवतश्रवणेन भवति। भागवतस्य श्रवणेनापि अस्माकं भगवतः दर्शनात् यत् सुखम् उपलभ्यते तत् सुखम् उपलभ्यते। यतः भगवान् वेदव्यासः वेदान् लीलया त्रिः विचार्य त्रिवारं वेदान् सर्वान् विचार्य विचार्य तत्साररूपेण उत्कृष्टं भागवतग्रन्थं रचयामास। त्रिवारं साक्षात् भगवान् वेदव्यासः सम्यक् आलोड्य वेदस्य यः सारः वर्तते तत्सारम् उद्धृत्य अन्ते अतः नारदस्य प्रार्थना अनन्तरम् अन्ते सः भागवतग्रन्थं रचयामास। अतः भागवतस्य अत्यन्तं महत्त्वं वर्तते। भगवान् ब्रह्म कार्स्नेन त्रिः अन्वीक्ष्य मनीषया तद्दिः अपश्यत् कूटतिः आत्मन्यतो भवेत्। अतः अत्र अतः उच्यते ये वेदव्यासः दुष्टा तदेव उच्यते तद्भागवतं पुराणम् अपश्यत् इत्यर्थः। अपश्यत् तद्धि तद् अपश्यत् इत्यस्य भागवतं पुराणम् अपश्यत् अर्थात् भागवतं पुराणं रचयामास इति अर्थः। दुष्टानां मोहनाय च इति ब्रह्मतर्कवचनम्। त्रिवारं कुतः भगवान् एवं विचारयामास? साक्षात् वेदव्यासः त्रिवारं वेदं विचार्य तत्सारं स्वीकृत्य भागवतं रचयामास इति उक्तम्। त्रिवारं कुतो वा विचारितवान् भगवान् वेदव्यासः? सः भगवान् किल, सर्वज्ञः, सर्वं जानाति। एवञ्च त्रिवारं वेदस्य विचारं कृतवान् इति कुतो वा उच्यते इति चेत् दुष्टानां मोहनाय च इति ब्रह्मतर्कवचनम्। दुष्टानां मोहनार्थम् एवं कृतवान्। यद्यपि व्यासः सम्यक् ज्ञातवान् सर्वमपि, अथापि दुष्टानां कृते मोहनं भवेत् इति दृष्ट्या तथा त्रिवारं विशेषरूपेण वेदान् सर्वान् समालोड्य अनन्तरम् अहं भागवतं रचयामि इति उक्तवान्। तथा आवश्यकता नास्ति। दुष्टाः एवं दुष्टानां मनसि एवं भावना भवेत्। वेदव्यासोऽपि सम्यक् न ज्ञातवान्, वेदान् विचार्य अनन्तरम् एतत् कृतवान् इति तेषां मोहः भवेत् इति दृष्ट्या त्रिवारम् आलोड्य सः भागवतं रचयामास इति उच्यते। चकारेण एतदेव उच्यते। तद्दिह्य पश्यत् कूटस्थे रतिः आत्मन्यतो भवेत् इति उक्तम्। तद्भागवतं पुराणम् अपश्यत् नित्यज्ञानेन सिद्धञ्च पुनः पुनरवेक्षते लीलैव हरिर्देवो दुष्टानां मोहनाय च इति ब्रह्मतर्कवचनम्। ब्रह्मतर्के किं वर्तते? नित्यज्ञानेन सिद्धञ्च पुनः पुनरवेक्षते।
भगवतः विष्णोः यत् ज्ञानं वर्तते कृष्णस्य तत् ज्ञानं त्रिवारं वेदस्य पुनः पुनः वीक्षणेन उत्पन्नं ज्ञानं न, यतः भगवतः ज्ञानं नित्यज्ञानम्, अन्यस्मात् ज्ञानं न उत्पद्यते। इदानीं भागवतस्य पठनात् अस्माकं यथा ज्ञानम् उत्पद्यते, यतः अस्माकं ज्ञानम् अनित्यम्, अतः उत्पद्यते। भगवतः ज्ञानं पुनः न उत्पद्यते, नित्यं ज्ञानम्। अतः नित्यज्ञानेन सिद्धं च पुनः पुनरवेक्ष्यते। वेदव्यासः सर्वेष्वपि कालेषु नित्यज्ञानवान् वर्तते। अतः पुनः पुनः तस्य वेदस्य अवेक्षणं त्रिवारं वीक्षणम् इत्यादिकं यद्यपि नास्ति, परन्तु लीलयैव हरिर्देवो पुनः पुनरवेक्ष्यते। पुनः पुनः वेदानाम् अवेक्षणं कृतं वा न वा? कृतं। वेदव्यासेन पुनः पुनः त्रिवारं वेदानां वीक्षणं कृतं वा न वा? कृतं। कुतः कृतम् एवं चेत् इति चेत्, कुतः इति चेत् लीलयैव करोति। लीलयैव हरिर्देवो पुनः पुनरवेक्ष्यते। तस्मादेव वेदाः बहिरागताः, निःश्वासरूपेण बहिरागताः। तान् वेदान् एव हरिः भगवान् विष्णुः लीलयैव पुनः पुनः पश्यति। तावदेव। अज्ञात्वा पुनः पुनः दर्शनम् इति नास्ति। दुष्टानां मोहनाय च इति उक्तम्। पुनः पुनः असुराणां पुनः मोहनार्थं सः पुनः पुनः दृष्टवान्। लीलयैव पुनः पुनः वेदं विचार्य भागवतं सः लिखितवान् इति दुष्टानां मोहनं भवेत् इति दृष्ट्या एवं चकार भगवान् वेदव्यासः इति ब्रह्मतर्के उक्तम्। भगवान् ब्रह्मकार्त्स्नेन त्रिहि अन्वीक्ष्य मनीषया तद्दिह्यपश्यत्कूटस्थे रतिः आत्मन्यतो भवेत् इति उक्तम्। अत्र अर्थः रतिः आत्मन्यतो भवेत्। अतः रतिः भक्तिलक्षणा रतिः हरौ निर्विकारे आत्मनि यतः ग्रन्थात् अभ्यस्तात् अन्वीक्ष्य आलोच्य यतः ग्रन्थात् अभ्यस्तात् आत्मनि कूटस्थे निर्विकारे हरौ भक्तिलक्षणा रतिर्भवेत्। अतः तद्भागवतं पुराणम् अपश्यत्। अतः भागवतं पुराणं सः अपश्यत् इति उक्तम्। रतिः आत्मनि अतो भवेत्, भक्तियोगो यतो भवेत् इति उक्तं किल, तदेव रतिः आत्मनि अतो भवेत्। कूटस्थे आत्मनि अतो भवेत् रतिः निर्विकारे हरौ भक्तिलक्षणा रतिः अस्माकं भवेत् इति सज्जनानुकम्पेन भगवान् वेदव्यासः भागवतम् अपश्यत् इति उच्यते। भगवान् सर्वभूतेषु लक्षितश्चात्मना हरिः दृश्यैः बुद्ध्यादिभिः द्रष्टा लक्षणैः अनुमापकैः। हरये नमः। हरये नमः। हरये नमः। हरये नमः।